वराह पुराणम् एकोन चत्वारिंशोऽध्यायः अथ मत्स्य द्वादशी व्रतम् सत्य तपो दुर्वास संवादः अवस्था भेदथ शरीरस्य त्रयो भेदाः ब्राह्मणादिषु चतुर्भेदं कर्मकाण्डं दशमीमारभ्य द्वादशी प्रभृति व्रताचार नियमाः चतुःकुम्भादिदानं व्रतपूर्तौ ब्राह्मण भोजनादिकं व्रतस्याचरणेन महाफलश्रुतिः अस्य श्रवणफलम् सत्यतपावाच भगवन्द्वे शरीरे तो इति यत्तरि कीर्तितम् तन्मे कथय भेदं वै केते ब्रह्म विदाम्बर दुर्वासावाच न द्वे त्रीणि शरीराणि वाच्यं तद्विपरीतकम् विभोगायतनं चैव त्रिशरीराणि प्राणिनां प्रागवस्तमधर्माख्यं परिज्ञानविवर्जितम् अपरं सव्रतं तद्धि ज्ञेयमत्यन्तधार्मिकम् धर्माधर्मोपभोगाय यत्तृतीयमतीन्द्रियम् तत्त्रिभेदं विनिर्दिष्टं ब्रह्मविद्भिर्विचक्षणैः यातनाधर्मभोगश्च भुक्तिश्चेत्ति त्रिभेदकम् यस्तु भाव पुरा ह्यासीत् प्राणिनो निघ्नतः स वै तत्पापाख्यं शरीरं ते पापसंज्ञं तदुच्यते इदानीं शुभवृत्तिं तु कुर्वतस्तप आर्जवम् अपरं धर्मरूपं तु शरीरं ते व्यवस्थितम् अपरं धर्मरूपं तु शरीरं ते व्यवस्थितम् तेन वेदपुराणानि ज्ञातुमर्हस्य संशयम् यदाष्टाकं संपरिवर्तते पुमां तदा त्रयवस्था परिकीर्त्यते तु वै गताष्टवर्गस्त्रिगतः सदाशुभः स्थिरो भवेदात्मनि निश्चयात्मवान् यदा पञ्च पुनः पञ्च पञ्च पञ्चापि सत्यजेत् एकमार्गस्तदा ब्रह्म शाश्वतं लभते नरः सत्यतपावच भगवन् यदि विज्ञानं शरीरं नोपजायते तदा केन प्रकारेण परं ब्रह्मोपलभ्यते दुर्वासावाच कर्मकाण्डं ज्ञानमूलं ज्ञानं कर्मादिकं तथा एतयोरन्तरं नास्ति यथा स्म मृदयोर्मुने कर्मकाण्डं चतुर्भेदं ब्राह्मणादिषु कीर्तितम् तत्र वेदोक्तकर्माणि त्रयः कुर्वन्ति नित्यशः त्रिशुश्रूषामथैकस्तु एषा वेदोदिता क्रिया एतान् धर्मानवस्थाय ब्रह्मणोपास्तिं रोचते तस्य मुक्तिर्भवेन्नूनं वेदवाधर तस्य च
सत्यतपोवच यदेतत् परमं ब्रह्म त्वया प्रोक्तं महामुने तस्य रूपं न जानन्ते योगिनोपि महात्मनः अनामम सगोत्रं च अमूर्तं मूर्तिवर्जितम् कथं स ज्ञायते ब्रह्म संज्ञानामविवर्जितम् तस्य संज्ञां कथय मे वेदमार्ग व्यवस्थिताम् दुर्वासा उवाच यदेतत् परमं ब्रह्म वेदव्यासेषु पठ्यते सद्देव पुण्डरीकक्षः स्वयं नारायणपरः स यज्ञैर्विविधैरिष्टैर्दानैर्दत्तैश्च सत्तम प्राप्यते परमो देवः स्वयं नारायणो हरिः सत्यतपोवाच भगवन् बहुवित्तेन ऋत्विक् भर्वेदपारगैः प्राप्यते पुण्यकृद्भिः क्वचित् यज्ञः कथञ्चन तेन प्राप्तेन भगवान् लभ्यते दुःखतो हरिः वित्तेन च विना दानं दातुं विप्र न शक्यते विद्यमानेऽपि न मतिः कुटुम्बासक्तचेतसः तस्य मोक्ष कथं ब्रह्मन् सर्वथा दुर्लभो हरिः अल्पायासेन लभ्येत येन देव सनातनः तन्मे सामान्यतो ब्रूहि सर्ववर्णेषु यद्भवेत् दुर्वासा उवाच कथयामि परं गुह्यं रहस्यं देवनिर्मितं धरण्यायकृतं पूर्वं मज्जन्त्या तु रसातले पृथिव्या पार्थिवो भावः सलिलेनातिरेचितः तस्मिन् सलिलमग्ने तु पृथ्वी प्रायत्रसातलम् सा भूतधारिणी देवी रसातलगताशुभा आराधयामास विभुं देवं नारायणं परम् उपवासव्रतैर्देवी नियमैश्च पृथग्विधैः कालेन महता तस्याः प्रसन्नो गरुडध्वजः उज्जहार स्थितौ चे मां स्थापयामास सो व्ययः सत्यतपोवाच कोऽसौ धरण्या सञ्चीर्ण उपवासो महामुने कानि व्रतानि च तथा एतन्मे वक्तुमर्हसि दुर्वासा उवाच यदा मार्गशिरे मासि दशम्यां नियतात्मवान् कृत्वा देवार्चनं धीमान् अग्निकार्यं यथाविधि शुचैवासा प्रसन्नात्मा हव्यमन्नं सुसंस्कृतं भुक्त्वा पञ्चपदं गत्वा पुनः शौचं तु पादयोः कृत्वाष्टाङ्गुलमात्रं तु क्षीरवृक्षसमुद्भवम् भक्षये दन्तकाष्ठं तु तत आचम्य यत्नतः स्पृष्ट्वा द्वाराणि सर्वाणि चिरं ध्यात्वा जनार्दनम् शङ्खचक्रगदापाणिं किरीटिं पीतवाससम् प्रसन्नवदनं देवं सर्वलक्षणलक्षितम् ध्यात्वा पुनर्जलं हस्ते
गृह्य भाणुं जनार्दनम् ध्यात्वार्ध्यं तापयेत्तस्य करतो येन मानवः एवमुच्चारयेत्वाचं तस्मिन् काले महामुने एकादश्यां निराहारः स्थित्वा हमपरेहणि भोक्ष्यामि पुण्डरीकाक्ष शरणं मे भवाच्युत एवमुक्त्वा ततो रात्रौ देवदेवस्य सन्निधो जपन्नारायणायेते स्वपे तत्र विधानतः ततप्रभाते विमले नदीं गत्वा समुद्रगाम् इतरां वा तडागं वा गृहे वा नियतात्मवान् आनीय मृत्तिकां शुद्धां मन्त्रेणानेन मानवः धारणं पोषणं त्वत्तो भूतानां देवी सर्वदा तेन सत्येन मे पापं यावन्मोचय सुव्रते ब्रह्मांडो धरतीर्थाणि करैस्पृष्टाणि देवते तेने मां मृत्तिकां स्पृष्ट्वा मा लभामि त्वयोदितां त्वयि सर्वे रसा नित्याः स्थिता वरुण सर्वदा तेने मां मृत्तिकां प्लाव्य पूतां कुरु मम चिरम् एवं मृदं तथा तोयं प्रसाद्यात्मानमालभेत् त्रिकृत्वा शेष मृदया कुण्डमालिक्य वैजले ततस्तत्र नरः सम्यक् चक्रवर्त्युपचारतः स्नात्वा चावश्यकं कृत्वा पुनर्देवगृहं व्रजेत् तत्राराध्य महायोगिं देवं नारायणं प्रभुं केशवाय नमः पादौ कटिं दामोदराय च ऊरुयुग्मं नृसिंहाय ऊर श्रीवत्सधारिणे कंठं कौस्तुभनाथाय वक्ष श्रीपतये तथा त्रैलोक्य विजयायेते बाहु सर्वात्मने शिरः रतांगधारिणे चक्रं शंकरायेते वारिजं गंभीरायेते च गदां अंभोजं शांतिमूर्तये एवमभ्यर्च्य देवेशं देवं नारायणं प्रभुम् पुनस्तस्याग्रतकुम्भान् चतुरस्थापयेद्बुधः जलपूर्णान् समाल्यांश्च सितचन्दनलेपितान् च्योतपल्लवसग्रीवान् सितवस्त्रावगुण्ठितान् स्थगितान् ताम्रपात्रैश्च तिलपूर्णैः सकाञ्चनैः चत्वारस्ते समुद्रास्तु कलशा परिकीर्तिताः तेषां मध्ये शुभं पीठं स्थापयेत् वस्त्रगर्भितं तस्मिन् सौवर्णरौप्यं वा ताम्रं वा दारवं तथा अलाभे सर्वपात्राणां पालाशं पात्रमिष्यते तोयपूर्णं तु तत्कृत्वा तस्मिन् पात्रे ततो न्यसेत् सौवर्णं मत्स्यरूपेण कृत्वा देवं जनार्दनं वेदवेदाङ्गसंयुक्तं श्रुतिस्मृतिविभूषितं तत्राणेकविधैर्भक्षैः
फलैः पुष्पैश्च शोभितम् गन्धधूपैश्च वस्त्रैश्च अर्चयित्वा यथाविधि रसातलगतवेद यथा देवत्वया हृताः मत्स्यरूपेण तद्वन्मां भवानुद्धर केशव एवमुच्चार्य तस्याग्रे जागरं तत्र कारयेत् यथा विभव सारेण प्रभाते विमाले तथा चतुर्णां ब्राह्मणानां च चतुरोदापयेद्धठान् पूर्वं तु बह्वृचे दद्या छन्दोगे दक्षिणं तथा यजुःशाखान्विते दद्यात् पश्चिमं घटमुत्तमम् उत्तरं कामतो तद्याद् एष एव विधिस्मृतः ऋग्वेद प्रीयतां पूर्वे सामवेदस्तु दक्षिणे यजुर्वेद पश्चिमतो अथर्वश्चोत्तरेण तु अनेन क्रमयोगेन प्रीयतामिति वाचयेत् मत्स्यरूपं च सौवर्णम् आचार्याय निवेदयेत् गन्धधूपादिवस्त्रैश्च सम्पूज्य विधिवत्क्रमात् यस्विमं सरहस्यं च मन्त्रं चैवोपपादयेत् विधानं तस्य वैदत्वा फलं कोटिगुणोत्तरम् प्रतिपद्य गुरुं यस्तु मोहात् विप्रतिपद्यते सज्जन्मकोटि नरके पच्यते पुरुषाधमः विधानस्य प्रदातायो गुरुरित्युच्यते बुधैः एवं दत्त्वा विधानेन द्वादश्यां विष्णुमर्च्य च विप्राणां भोजनं कुर्यात् यथाशक्त्या सदक्षिणम् ताम्रपात्रैश्च सतिलैः स्थगितान् कारयेद्घटान् तत्र सज्जलपात्रस्थं ब्राह्मणाय कुटुम्बिने देवं दद्यान् महाभागस्ततो विप्रांश्च भोजयेत् भूरिणा परमान्नेन ततः पश्चात् स्वयं नरः भुञ्जीत सहितो बालैर्वाग्यत संयतेन्द्रियः अनेन विधिना यस्तु धरणीव्रत कृण्णरः तस्य पुण्यफलं चाग्र्यं शृणु बुद्धिमताम्बर यदि वक्त्र सहस्राणि भवन्ति मम सुव्रत आयुश्च ब्रह्मणस्तुल्यं भवेत् यदि महाव्रत तदानीमस्य धर्मस्य फलं कथयितुं भवेत् तथाप्युद्देशतो ब्रह्मन् कथयामि शृणुष्वत दश सप्त दश द्वे च अष्टौ चत्वार एव च लक्षायुतानि चत्वारि एकस्तं स्याच्चतुर्युगम् तैरेकसप्ततियुगं भवेन्मन्वन्तरं मुने चतुर्दशाहो ब्रह्मस्तु तावते रात्रि ऋष्यते एवं त्रिंशद्दिनो मासस्ते द्वादश समास्मृता तेषां शतं ब्रह्मणस्तु आयुर्नास्त्यत्र संशयः यः सकृद्वादशीमेताम् अनेन विधिना क्षिपेत् स ब्रह्मलोकमाप्नोति तत्कालं चैव तिष्ठति
ततो ब्रह्मोपसंहारे तल्लयं तिष्ठति चिरम् पुनःसृष्टो भवेद्देवो वैराजानं महातपाः। ब्रह्महत्यादि पापाणि इह लोक कृतान्यपि अकामे कामतो वापे तानि नश्यन्ते तत्क्षणात्। इह लोके दरिद्रोयो भ्रष्टराज्योत वा नृपः उपोष्यतां विधानेन स राजा जायते ध्रुवम्। अन्ध्या नारी भवेत्यातो अनेन विधिना शुभा उपोष्यते भवेत्तस्या पुत्र परमधार्मिकः। अगम्या गमनं येन कृतं जानाति मानवः स इमं विधिमासाद्य तस्मात् पापात् विमुच्यते। ब्रह्मक्रियाया लोपेन बहुवर्षकृतेन च उपोषे मां सकृद्भक्त्या वेदसंस्कारमाप्नुयात्। किमत्र बहुनोक्तेन न तदस्ति महामुने अप्राप्यं प्राप्यते नैव पापं वा यन्न नश्यति। अनेन विधिना ब्रह्मन् स्वयमेव ह्युपोषिता धरण्या मग्नया तात नात्र कार्या विचारणा। अदीक्षिताय नो देयं विधानं नास्तिकाय च देव ब्रह्मद्विषे वापि न श्राव्यं तु कदाचन। गुरु भक्ताय दातव्यं सद्य पाप प्रणाशनम्। इह जन्मनि सौभाग्यं धनं धान्यं वरस्त्रियः भवन्ति विविधायस्तु उपोष्य विधिना ततः। यैमं श्रावयेद्भक्त्या द्वादशी कल्पमुत्तमम् शृणोति वास पापैस्तु सर्वैरेव प्रमुच्यते। इति श्रीवराहपुराणे भगवच्छास्त्रे एकोनचत्वारिंशोऽध्यायः।